विषेमदेवहितं यदायुः स्वस्ति नो इन्द्रो रुद्रश्रवाः यामदेवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैर्मुष्टमाय चेष्मते शूराय च नमः शूराय च बबिन्सोतस्याय च सरस्याय च शिवतराय च नमस्तीर्त्याय च कुल्याश्च वदामसिः यथा नः सर्वमिज्जगदयक्ष्मगुं सुमानासत अध्यवोच्छदश्च मे तिलाश्च मे मुद्गाश्च मे युक्तकेशाय च सहस्राक्षाय च शतधन्वने च देवा यज्ञमतन्मत वसन्तः देवा यज्ञयन् मुखं किमशको बाहो कावुक्रप्रविद्वान् प्रदिश्य सदस्रः यज्ञपन्थाय नाय विद्ये यज्ञवयजन्त देवाः